नमो नमः। अस्याम इपिजी पाठशाला कार्यक्रमे भवतां सर्वेषां हार्दं स्वागतम्। डॉक्टर शत्रुघ्न पाणिग्राही नाम्नाहम् अधुना श्री सोमनाथ संस्कृत विश्वविद्यालये स्नातकोत्तर विभागे वेद कक्षायां सहायक आचार्य पदव्यां कार्यरतोऽस्मि। अधुना वेद वेदांग संकायस्य अध्यक्षोऽस्मि। अस्मिन् पाठ्यक्रमे आदौ मित्रावरुणयोः सूक्तस्य प्रारंभे वेदः भवति नित्यः शाश्वतः परमात्मना निःश्वासो भूतोऽयं वेदः। अतः आचार्य सायणेन उक्तं यस्य निशसितं वेदाः यो वेदेभ्योऽखिलं जगत् निर्ममं तमहं वन्दे विद्यातीर्थ महेश्वर। अर्थात वेदः भवति परमात्मनः निःश्वासभूतः त्रिकालबाध्यः शाश्वतः अपौरुषेयः। अतः आचार्य सायणेन उक्तम् अपौरुषेयं वाक्यं वेदः। इष्ट प्राप्ति अनिष्ट परिहारार्थम औलौकिक उपायं यो वेदयति स वेदः। अर्थात अनेन किं भवति? इष्ट प्राप्ति भवति, औलौकिक उपायं भवति अपि। अतः वेद शब्दस्य अर्थात् एव ज्ञायते धर्मार्थ काम मोक्ष चतुर्विध फल प्राप्त्यर्थं वेदाः वर्तन्ते। वेद ज्ञाने, वेद विचारणे, वेद सत्तायां, विदुर्लाभे इति वेद शब्दस्य चत्वारः अर्थाः भवन्ति। तत्र वेदस्य गुणगानं स्वयं परमात्मनः गुणगानं भवति। अतः यदा कदा वेदवित् ब्राह्मणं दृष्ट्वा स्मृत्वा नमस्कुर्यात् इति तत्र ऋग्वेदभाष्यभूमिकायाम् उक्तं। यतोहि सर्वे देवाः वेदवित् ब्राह्मणे वसन्ति। यथा राष्ट्र संचालनार्थं जनाः विभज्य कार्यं कुर्वन्ति, तथैव सृष्टि संचालनार्थं परमात्मा सर्वेश्वरः ईश्वरः स्वयं स्वकीय शरीरं स्वकीय रूपं नानाभिः रूपैः विभज्य तत्र नानारूपैः स्वकीय स्वरूपस्य विविध रूपाणि विभिन्न नामभिः संबोध्यन्ते। ताः परमेश्वरस्य विविध रूपाः देवताः इति कथ्यते। अर्थात इयं विश्वं सृष्टि वर्तते। इयं सृष्टि कदा जाता कथं वा जाता कोऽपि वक्तुं न शक्यते। परन्तु इयं सृष्टि परमात्मनः सत्ताविशेषः, इयं सृष्टि एव परमात्मा इति वयं जानीमः शास्त्राणाम् अध्ययनात्। अतः एक एव परमेश्वरः स्वमहाभाग्यात् स्वकीय सामर्थ्यात् विविधेषु रूपेषु अर्थात विविध रूपाणि धृत्वा विभिन्न नामभिः संबोध्यन्ते। इंद्रं मित्रं वरुणमग्निमाहुरथ दिव्य सपूर्णोगरुत्पान् एकं सत विप्रा बहुधा वदन्ति। विप्रः नाम पंडितः बुद्धः सज्जनः
एक शब्द विप्रा बहुधा वदन्ति, एक एव परमेश्वरः, एक एव परम ब्रह्म, एक एव सर्वेश्वरः बहुधा वदन्ति। यथा लोकेषु भवति तथा देवेषु। अत्र यदि वयम् आह्वयाम रिक्षा अत्र आगच्छ, तर्हि रिक्षा न आगच्छति, रिक्षाचालकः रिक्षां नीत्वा आगच्छति। तथैव अत्रापि कस्यचिदपि देवस्य, एकस्य देवस्य वर्णनं भवति चेत्, तस्य स्तुतिः भवति चेत्, तर्हि तस्मिन् काले स एव देवः सर्वेषु श्रेष्ठः सर्वेश्वरः इति रूपेण स्तुतिः भवति। अत्रापि वरुणदेवस्य मित्रदेवस्य विषये चर्चा श्रूयते। यदा वरुणदेवस्य स्तुतिः भवति तस्मिन् काले वरुण एव सर्वेषु श्रेष्ठः, सर्वे देवाः तस्य अधीने एव तिष्ठन्ति। यदा मित्रदेवस्य स्तुतिः भवति तदा मित्रदेवः सर्वेषु श्रेष्ठः, सर्वे देवाः तस्य अधीने स्थित्वा एव तिष्ठन्ति। अर्थात् तस्मिन् समये स एव परम ब्रह्म सर्वव्यापकः शक्त सर्वशक्तिमान् इति मन्यते। अनेन स्पष्टं भवति यत् भवतु नाम देवाः बहुविधाः, कार्यानुसारेण एव तत्र देवानां पृथक् पृथक् नामानि भवन्ति, परन्तु ईश्वरः एक एव। अत्र पृथिव्यां जानि जानि तत्त्वानि, जानि जानि वस्तूनि दृश्यन्ते, तानि तानि सर्वाणि तत्त्वानि देवता इति शब्देन एव व्यवह्रियन्ते। प्राकृतिकशक्तिः, इयं प्राकृतिकशक्तिः एव तत्र दैवीशक्तिः वर्तते। वेदाः प्राकृतिकशक्तिः देवरूपः इति मन्यन्ते, स्वीकुर्वन्ति। अत्र वेदस्य मन्त्राणाम् अनुशीलनेन ज्ञायते यत् ओम अग्निर्देवता, वातो देवता, सूर्यो देवता, चंद्रमा देवता, वशवो देवता, रुद्रा देवता, दित्या देवता, मरुतो देवता, विश्वे देवा देवता, बृहस्पतिर्देवतेन्द्रो देवता, वरुणो देवता। एतेषां सर्वेषां देवानां पृथक् पृथक् रूपेण स्तुतिर्भवति, परन्तु अन्ततः गत्वा एक एव परमेश्वरः। महाभाग्यात् देवताया एक आत्मा बहुधा स्तूयते। अत्र मित्रावरुण सूक्ते मित्रा वरुणयोः घनिष्ठता संबंध वर्तते। अत्र वरुणस्य संबंधः मित्रेण साकं घनिष्ठतया कारणत्वात् द्वयोः एकरूपत्वं ऋषिभिः दर्शितं। तद् मित्रावरुण सूक्त इति नाम्ना ज्ञायते। अत्र ऋग्वेदे अनेकानि सूक्तानि सन्ति, तेषु मित्रावरुण सूक्तमेव अन्यतमं वर्तते। अत्र अस्य सूक्तस्य भौमत्री ऋषिः, त्रिष्टुप् छन्दः, मित्रावरुणौ देवते। मित्रावरुणौ ऋग्वेदसंहितायां सामान्यरूपे देवतेति प्रतिपादितः। यतोहि देवः सः भवति यः अपरेभ्यः किमपि प्रयच्छति। मित्रावरुणयोः देवयोः अनुशीलनेन ज्ञायन्ते एतौ अपि अस्माकं कृते धनं बलम् ऐश्वर्यम् अपि प्रयच्छन्ति। एते देवाः सर्वे देवाः यथा लोकोपकारकं कार्यं कुर्वन्ति, तद्वत् मित्रावरुणौ अपि अस्माकं कृते अपि तद्वत् एव कार्यं कुर्वन्तः सन्ति। अत्र द्वयोः देवयोः जुगलस्वरूपं मित्रावरुणौ इति कथ्यते। द्वयोः देवयोः द्वन्द्वसमासे देवता द्वन्द्वे च इति पाणिनीयसूत्रानुसारं पूर्वपदे आनड् आ अन्तादेशे भवति, येन मित्र इति स्थले मित्रा इति भवति। वरुणेन साकम् अस्य घनिष्ठता बहुलतया दृश्यते। आचार्य यास्केन स्वकीय निरुक्तग्रन्थे प्रोक्तम् अथापि मित्रावरुणेन संस्तूयते। उदाहरणं यथा आनो मित्रावरुणा। अत्र वरुणस्य स्वरूप वर्णनावसरे दृश्यते सः बाहुं भ्रामयति, रथं वाहयति, भोजनादिकम् अपि स्वीकरोति, तस्य शरीरं बलिष्ठं पृष्ठं वर्तते, सूर्यः तस्य नेत्रत्वात् दूरस्थपदार्थानां दृष्टिगोचरं करोति, स्वसहस्रनेत्रैः भुवनेषु उत्पद्यमानानां सर्वेषां कार्याणां निरीक्षणमपि
सः सम्यक्तया करोति। यथा मनुष्याणां हृदयेषु जायमानानां भावनानां ज्ञानमपि करोति। प्राणदायकः असुरशब्दः अस्य देवस्य कृते एव प्रयुक्तो भवति। वरुणस्य शासनाधीने नक्षत्राणि चन्द्रश्च गमनागमनं कुर्वन्ति। तस्य नियमः सर्वदा अविचलितः दृढश्च वर्तते। एतदर्थं सर्वे देवाः मानवाश्च अस्य वरुणदेवस्य व्रतपालने यत्नशीलाः भवन्ति। किमर्थं? यतोहि एषः भवत्येव अति कठोरदेवः। अतः कथ्यते अदवधाने व्रतानि इति। मित्रद्वयोऽपि यजमानैः स्तूयमानः सन् स्वोपदेशैः सर्वान् लोकान् नियन्त्रयन् स्वस्वकर्माणि एव नियोजयति। मित्रदेवः स्वीयया विभूत्या भूमिं द्यां च अवधारयन् पृथिव्यां कृषिकर्मरतान् यज्ञकर्मनिरतान् च सर्वान् जनान् साभिप्रायं सर्वदैव पश्यन् वर्तत इति श्रूयते ऋग्वेदे। आचार्य दयानन्दः स्वकीय भाष्ये मित्रावरुणौ इत्यस्य अर्थः करोति प्राण उदानौ विद्युत पवनौ सूर्यवायु जीवात्मा मनसि ब्राह्मण क्षत्रियौ इति। काठक संहितायां मित्रावरुण विषये श्रूयते यथा चक्षुश्च मनश्च मित्रावरुण। अपि च ब्राह्मण ग्रन्थेषु मित्रस्य सम्बन्धः अन्नासाकं वरुणस्य सम्बन्धः रात्र्या साकं वर्तते इति श्रूयते। मित्रः सुहृत् सहायकः सूर्यस्य रक्षणशक्तेः प्रतिनिधिरूपः। मित्रावरुणौ द्वौ एकस्मिन् रथेव आरोहणं कृत्वा चलतः इति ऋग्वेदे बहुषु स्थलेषु वर्णनं दृश्यते। एते द्विस्थानीय देवौ स्तः। भवन्तः जानन्ति तत्र द्विस्थानस्य प्रमुखदेवः भवत्येव तत्र आदित्यः वरुणः मित्रः। अत्र अस्य विश्वस्य नैतिकदेवतारूपेण द्वौ देवौ एतौ द्वौ एव परिचितौ भवतः। अत्र अस्य मित्रावरुणसूक्तस्य प्रथममन्त्रः पठामः। उद्वां चक्षुर्वरुणः सुप्रतीकं देवयोरेते सूर्यस्ततन्वान् अभियो विश्वा भुवनानि चष्टे समन्युं मर्त्येष्वाचिकेत। पदपाठः। उत वां चक्षुः वरुणा सुप्रतीकं देवयोः एति सूर्यः ततन्वान् अभि यः विश्वा भुवनानि चष्टे सः मन्युं मर्त्येषु आ चिकेत। अन्वयः। वरुणदेवयोः वां चक्षुः सुप्रतीकं सूर्यः ततन्वान् उत एति यः विश्वाभुवनानि अभिचष्टे सः मर्त्येषु मन्युं आचिकेत। पदार्थः। वरुणदेवयोः मित्रवरुणदेवयोः वां देवयोः चक्षुः प्रकाशकं तेजः सुप्रतीकं शोभनरूपम् एवं रूपम् अर्थात एवं रूपः आदित्यः ततन्वान् तेजो विस्तारयन् उत एति नाम उद्गच्छति। यः देवः विश्वाभुवनानि सर्वाणि भूतजातानि अभिचष्टे अभिपश्यति सः देवः मर्त्येषु मनुष्येषु मन्युं नाम स्तोत्रं कर्म वा आचिकेत आजानाति अर्थात सम्यक जानाति सम्यक ज्ञायते। व्याख्या। मित्रावरुणयोः युवयोः चक्षुः सूर्यः तेजो विस्तारयन् उद्गच्छति। यः सूर्यः सर्वाणि भुवनानि पश्यति सः मनुष्येषु विद्यमानं स्तोत्रं कर्म वा जानाति अर्थात मनुष्याः किं कुर्वन्ति तत्सर्वं सः जानाति। द्वितीय मंत्रः। प्रवांस मित्रा वरुणावृता वा विप्रो मन्मानि दीर्घश्रुदीर्यति यस्य ब्रह्माणि सुक्रतो अवाथ आयत क्रत्वा न शरदः प्रणीथे। पदपाठः। प्र वाम सः मित्रावरुणौ ऋता वा विप्रः मन्मानि दीर्घश्रोत इयर्ति यस्य ब्रह्माणि सुक्रतु इति सुक्रतु अवाथः आ यत क्रत्वा न शरदः प्रणीथे इति। अन्वयः। हे मित्रावरुणौ वां मन्मानि सह विप्रः ऋता वा दीर्घश्रुत इयर्ति यस्य ब्रह्माणि हे सुक्रतु अवाथः यत् क्रत्वा शरदः आप्रणीथे स उदीयते। पदार्थः। हे मित्रावरुणौ वाम अर्थात युवयोः मन्मानि मननीयानि स्तोत्राणि सः प्रसिद्धः विप्रः मेधावी ब्राह्मणः
ऋतावा नाम यज्ञवान दीर्घश्रोत चिरकालं श्रोता एवं मुक्तलक्षणो वसिष्ठः इयर्ति नाम प्रेरयति यस्य ऋषेः ब्रह्माणि स्तोत्राणि हे सुक्रतु शोभनकर्माणौ अवाथ रक्षतः यत् कृत्वा यत् कर्म शरदः बहून् संवत्सरान् आपूरयेथे। व्याख्या हे मित्रावरुणौ सः प्रसिद्धः मेधावी यज्ञशीलः महाविद्वान् वसिष्ठः युवयोः स्तोत्राणि प्रेरयति यस्य ऋषेः स्तोत्राणि युवां रक्षतः तथा यत् कर्म युवां बहून् संवत्सरान् असुरान् प्रणतां प्रापयतः। तृतीय मंत्रः प्रोरोर्मित्रावरुणा पृथिव्याः प्रदीवारुष्वाद बृहतः सुदानु स्पशो दधाथे ओषधीषु वृक्षुध यतो अनिमेषं रक्ष्यमाणा। पदपाठः प्र उरोः मित्रावरुणा पृथिव्याः प्र दिवः रुष्वात् बृहतः सुदानु इति सुदानु स्पशः दधाथे इति ओषधीषु विक्षु रुधक यतः अनमीषं रक्ष्यमाणा। अन्वयः हे मित्रावरुणा उरोः पृथिव्याः प्ररिरीचाथे तथा ऋष्वात् बृहतः दिवः परिस्विथे। हे सुदानु रुधग्यतः रक्ष्यमाण्य ओषधीषु विक्षु च अनिमेषं स्पशः दधाथे। पदार्थः हे मित्रावरुणा मित्रावरुणौ युवां उरोः विस्तीर्णायाः पृथिव्याः अपि प्ररिचाथे प्रकृष्टौ स्तः तथा ऋष्वात् नाम गुणैर्महतः बृहतः स्वरूपतो अतिमहतः बृहतः नाम स्वरूपतो अतिमहतः दिवः द्युलोकादपि परिस्विथे प्ररिचाथे। हे सुदानु हे उत्तमदातारौ रुधक नाम सत्येन यतः विवेकात् रक्ष्यमाणाः ओषधीषु निरन्तरं रक्षन्तौ जुवां वनस्पतिषु विक्षु प्रजासु निमित्तभूतासु अनिमेषम् अव्यवधानं स्पशः रूपं दधाथे धारयेथे। व्याख्या हे मित्रावरुणौ युवां विस्तीर्णायाः पृथिव्या अपि प्रकृष्टौ स्तः। हे उत्तमदातारौ युवां गुणतः रूपतश्च महतः अंतरिक्षलोकादपि श्रेष्ठौ स्तः। सत्यविवेकयोः आचरणं कुर्वाणान् मनुष्यान् निरन्तरं रक्षन्तौ युवां ओषधीषु प्रजासु च रूपं धारयेथे। चतुर्थमन्त्रः शशामित्रस्य वरुणस्य धाम सुषुमो रोदसी वद्वधे महित्वा अयनमाशा अयज्वाना मयूराः प्रयज्ञमन्मा मृजनं तिराते। पदपाठः शंस मित्रस्य वरुणस्य धाम सुषुमः रोदसी इति वद्वधे महित्वा अयन मासाः अयज्वानाम् अवीराः प्रयज्ञमन्मा वृजनं तिराते। अन्वयः हे ऋषे मित्रस्य वरुणस्य च धाम शंस ययोः सुषुमः रोदसी महित्वा वद्वधे अयज्वानं मासाः अवीरा अयन तदुपरितः यज्ञमन्मा वृजनं प्रविराते। पदार्थः हे ऋषे मित्रस्य वरुणस्य च मित्रावरुणयोः धाम तेजः स्थानं वा शंस स्तुहि ययोः सुषुमः बलं रोदसी दाव्या पृथिव्यो सह वर्तमाने महित्वा स्वमहत्वेन वद्वधे अर्थात बध्नाति पृथक स्थापयति। अयज्वानाम् अननुष्ठातॄणां मासाः
कालावयवाः अवीराः अपुत्राः अयन यन्तु नाम गच्छन्तु। तद विपरीतः यज्ञमन्माः यज्ञार्थ अतिमान यज्वा भृजनम नाम बलम प्रतिराते प्रवर्धयन्तु। हे ऋषे मित्रस्य वरुणस्य च तेजः स्थानं वास्तु हि योयोः बलं स्वमहत्वेन द्यावा पृथिव्यौ पृथक् स्थापयति। अयज्वानां कालाः पुत्रहिता एव गच्छन्तु किन्तु यज्वा बलं प्रवर्धयन्तु। अर्थात ये यज्ञ संपादयन्ति तेषां बुद्धिर्भवतु, ये यज्ञं न कुर्वन्ति तेषां विनाशं भवति। अमूरा पंचमन्त्रः अमूरा विश्वा वृषणा युमा वाम नयासु चित्रं ददृशे न यक्षं द्रुह सचन्ते अनुरुता जनानां नौवां निर्ण्यान्य चिते अभूवन्। पदपाठः अमूरा विश्वा वृषणौ इमः वां न यासु चित्रं ददृशे न यक्षं द्रुहः सचन्ते अनुरुता जनानां न वां निर्ण्यानि अचिते अभूवन्। अन्वयः हे अमूरा विश्वावृषणौ वाम इमः स्तुतिवचांसि क्रियन्ते यासु नाम स्तुतिषु चित्रं न ददृशे न यक्षं दृश्यते जनानाम् अनुरुता स्तोत्राणि द्रुहः सचन्ते न महान्तः वाम निर्ण्यानि न अचिते अभूवन्। पदार्थः हे अमूरा अमूढौ बुद्धिमन्तौ विश्वा विश्वव्याप्तौ वृषणौ वर्षितारौ वाम युवाभ्याम इमाः इमानि स्तुतिवचांसि क्रियन्ते यासु स्तुतिषु चित्रं नाम आश्चर्यं न ददृशे न दृश्यते न यक्षं न पूजा दृश्यते। अर्थात प्रयत्नेन क्रियमाणमपि स्तोत्रं युवां न चमत्करोति। जनानां लोकानाम् अनुरुता अस्तुत्य विषयाणि स्तोत्राणि द्रुह द्रोग्धारः सचन्ते सेवन्ते न महान्तः वाम युवाभ्यां निर्ण्यानि रहस्यमय स्तोत्राणि अचिते अज्ञानाय न अभूवन् न भवति न भवन्ति। व्याख्या हे बुद्धिमन्तौ कामनदायकौ मित्रावरुणौ युवयोः कृते इमानि स्तोत्राणि क्रियन्ते येषु स्तोत्रेषु न किमपि आश्चर्यं दृश्यते। अर्थात प्रयत्नेन क्रियमाणमपि स्तोत्रं युवां न चमत्करोति। जनानाम् असत्यस्तोत्राणि द्रुग्धारो जनाः सेवन्ते न महान्तो जनाः। युवयोः कृते क्रियमाणानि रहस्यानि अपि स्तोत्राणि अज्ञानाय न भवन्ति। षष्ठमन्त्रः समो वाम यज्ञं मह्यं नमोभिर्हुवे वाम मित्रा वरुणा सवाधः प्रवाम मन्मा नृचसे नवानि कृतानि ब्रह्म जुजुषन् निमानि। पदपाठः सम उ इति वाम यज्ञं मह्यं नमभिः हुवे वाम मित्रावरुणा सवाधः प्र वाम मन्मानि रुचसे नवानि कृतानि ब्रह्म जुजुषन् इमानि। अन्वयः हे मित्रावरुणौ वाम यज्ञं नमोभिः समु मह्यम। तदर्थम हे मित्रावरुणौ वाम संबाधः हुवे वाम रुचसे नवानि मन्मानि प्रभवन्तु मया कृतानि इमानि ब्रह्म युवां जुषस्व। पदार्थः हे मित्रावरुणौ
वाम युवयोः यज्ञं यागं नमोभिः नमस्कारैः स्तुतिभिः समो मह्यं संपूजयाम्यहम्। तदर्थं हे मित्रा वरुणौ वाम युवयोः वाम युवां सबाधः बाधायुक्तोऽहं हुबे आह्वयामि। बाधा परिहाराय वाम युवां रुचसे सेवितुं नवानि नाम नूतनानि स्तुत्यानि वा मन्मानि स्तोत्राणि प्रभवन्तु। मया कृतानि इमानि इदानीं क्रियमाणानि ब्रह्म नाम स्तोत्राणि युवां जुजुषान् युवां प्रीणयन्तु। अत्र व्याख्या हे मित्रा वरुणौ युवयोः यज्ञं नमस्कारैः संपूजयाम्यहम्। तदर्थं बाधानिवारणाय युवाम् आह्वयामि। युवयोः कृते नूतनानि स्तोत्राणि रच्यन्ताम्। मया क्रियमाणानि स्तोत्राणि युवां प्रीणयन्तु। सप्तममन्त्रः इयं देवपुरोहितिर्युवभ्यां यज्ञेषु मित्रावरुणावकारे विश्वानि दुर्गा पिप्रुतं तिरोनो यूयं पात स्वस्तिभिः सदा नः। पदपाठः इयं देवा पुरोहितिः युवभ्यां यज्ञेषु मित्रावरुणौ अकारि विश्वानि दुर्गा पिप्रुतं तिरः नः यूयं पातः स्वस्तिभिः सदा नः। अन्वयः हे देवाः मित्रावरुणौ प्रति इयं पुरोहितिः युवाभ्यां यज्ञेषु अकारि युवां विश्वानि दुर्गां पिप्रुतं नः वाधाः तिरः यथा यूयं स्वस्तिभिः नः सदा पात। पदार्थः हे देवाः हे देवगणाः मित्रवरुणौ तन्नामक देवौ प्रति इयं न एषा पुरोहितिः पुरोधास्त्वं युवाभ्यां यज्ञेषु नाम यागेषु अकारि नाम विहितम्। अर्थात एषा पुरोहितिः युवाभ्यां मित्रावरुणाभ्यां कृते यज्ञेषु कर्मविशेषेषु अकारि युवां विश्वानि सर्वाणि दुर्गाम् अर्थात दुर्गमनानि दुस्साध्यानि कर्माणि पिप्रुतं पूरयतं नः अस्माकं वाधाः तीरः अर्थात दूरे कुरुतं तथा यूयं स्वस्तिभिः कल्याणबुद्धिभिः वचनैश्च नः अस्माकं सदा सर्वदा पात नाम रक्षता। अस्मिन् सूक्ते ऋषि वसिष्ठः अस्माकं धनं पशुं बलं च रक्षणार्थं मित्रावरुणयोः स्तुतिं करोति। अस्मिन् सूक्ते चतुर्थमन्त्रे श्रूयते यः यज्ञसम्पादनं न करोति अर्थात यज्ञरहितः भवन्ति तस्य पुत्रहानिर्भवति अपुत्रज्ञः भवति। अपि च यः जनः यज्ञ सम्पादयति सः आयु विद्या बुद्धि बलं यशं च प्राप्नोति। अस्मिन् सूक्ते यज्ञस्य महिमा दरीदृश्यते। यज्ञस्य महिमा एतादृशं वर्तते यत् जे खलु अचेतनाः चेतनरहिताः तेपि यज्ञ कर्तुम् इच्छा प्रकटयन्ति। श्रूयते सर्पाः सत्रयामास वनस्पतयः सत्रयामास। अत्र वनस्पतीनां सर्पाणां च यज्ञ कर्तुं
समर्थभावात् सत्त्वेपि एते किमर्थं यज्ञं कर्तुमेव प्रभवन्ति चे मानवाः ते सक्षमा सत्त्वेपि ते किमर्थं यज्ञ सम्पादयितुम् इच्छा न प्रकटयन्ति। अत्र किमर्थं यज्ञस्य महिमा वर्तते, किमस्ति यज्ञस्य तात्पर्यम्, अस्य सूक्तस्य पर्यालोचनेन ज्ञायते यत् अस्माकं कर्म सः सम्यक्तया जानाति मित्रदेवः। मित्रवरुणयोः सम्बन्धे ऋषिः कथयति अस्माकं किम् अस्ति कर्म सः जानाति। वयम् अकर्म कर्म यत्किमपि कुर्मः तत्सर्वं तस्मिन् विषये तस्य ज्ञानं वर्तते। अत्र यज्ञकर्मणि यदि वयं किमपि दास्यामः चेत् तद् मित्रावरुणयोः समीपं गच्छति, अर्थात् सूर्यस्य सान्निध्यं गच्छति, यद्द्वारा भवन्तः जानन्ति मित्र इति सूर्यः, वरुणः इति नाम तत्र जलम्, अत्र मित्र इति अग्निजलम्। मित्र तत्र घनात्मकः, वरुणं नाम जलं ऋणात्मकः। धनात्मकः ऋणात्मकः अनयोः मेलनं यदा भवति तदा वृष्टिर्भवति। अर्थात् अग्निसोमात्मकं जगत्। अग्नौ यद्यपि किमपि दीयते तत् आदित्यलोकं गच्छति। तत्र अग्नौ घृतं दीयते चेत्, हविर्दीयते चेत् तर्हि हविर्भवत्येव तत्र वरुणम्, अग्निः भवत्येव तत्र मित्रम्। अग्निसोमात्मकं जगत्। अत्र अनेन किं भवति, एलोक् इति अम्लस्य उत्पत्तिर्भवति। एलोक् इति अम्लस्य कार्यं किमस्ति? एलोक् इति अम्लस्य कार्यमस्ति ओजनस्तरस्य वृद्धिः। ओजनस्तरस्य वृद्धेः कारणं भवत्येव एलोक् अम्लम्। एलोक् अम्लस्य निर्माणे यदा घनीभवनप्रक्रिया भवति तदा एलोक् स्तरम् अतिक्रम्य न गच्छति, अतः वृष्टिर्भवति। वृष्टेः अन्नं जायते, अन्नात् प्रजाः जायन्ते। अतः यज्ञस्य महिमा न तु केवलं वैदिककाले आसीत्, इदानीन्तनसमयेपि वर्तते एव। याः इदानीं पर्यावरणसमस्याः दृश्यन्ते ताः सर्वाः समस्याः समाधायितुं यज्ञ एव एक एव उपायः वर्तते। अतः इदानीन्तनसमये जनाः पापं कुर्वन्ति, पुण्यस्य फलं न इच्छन्ति, परन्तु पुण्यं न कुर्वन्ति, पुण्यस्य फलम् इच्छन्ति। पापं कुर्वन्ति परन्तु पापस्य फलं न इच्छन्ति। पुण्यस्य फलम् इच्छन्ति, पुण्यं नेच्छन्ति मानवाः, पापस्य फलं नेच्छन्ति, पापं कुर्वन्ति मानवाः। यज्ञ वै श्रेष्ठतमः कर्म। यज्ञकर्मणा आत्मशुद्धिर्भवति, अनन्तरं ब्रह्मज्ञानेन तत्र मुक्तिर्भवति। अतः ज्ञानकर्मसमुच्चयो भावः अपेक्षते। मित्रावरुणसूक्ते कर्मणः प्राधान्यं वर्तते। अर्थात् यज्ञ सम्पादितुं वसिष्ठऋषिः जीवेभ्यः मानवान् वा प्रचोदयति, कथयति। अत्र वयं जानीमः, यदि वयं किमपि पापं कुर्मश्चेत् तदपि जानाति, मित्रं जानाति। अतः
अस्माकं मुख्यकर्म अस्ति, अस्माकं परमलक्ष्यमस्ति सत्कर्मकरणं। सत्कर्मसम्पादनेन अस्माकं लाभो भविष्यति, अस्माकं जगतः दृढो भविष्यति, सुस्थं भविष्यति, विश्वस्थितिः सुदृढा भविष्यति, जनाः सुखिनः भविष्यन्ति। अतः निष्कर्षरूपेण वक्तुम् इच्छामि यत् अस्माकं बुद्धिः, अस्माकं कर्म, अस्माकं चिन्ताधारा, अस्माकं भावना तादृशी भवेत् येन इयं सृष्टिः सम्यक् रूपेण चलिष्यति। अस्तु, नमो नमः।